स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवा भूत्रवः। श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाभ्यश्रुतं खम्बः कश्चन सम्पपात चलितोऽभ्यम्भोजभूर्विष्टरात्। दैत्ये दिक्षु विसृष्टचक्षुषि महासम्भ्रम्भिणी स्तम्भतः सम्भूतं न मृगात्मकं न मनुजाकारं वपुस्ते विभो। किं किं भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फूजद्धवलोग्ररोमविगसत् वर्ष्मा समाजृम्भताः। तप्तस्वर्णसवर्णगूर्णत् अतिरुक्षाक्षं सडाकेसरप्रोत्कम्ब प्रणिकुम्बिताम्बरम् अहो जिया तवेदं वपुः। व्याप्तव्याप्तमहादरी सखमुखं खड्गोग्रवल्घन्महाजिह्वा निर्गम दृश्यमानसुमहा दंष्टायुगोट्टामरम्। उत्सर्भत्वलिभङ्गभीषणहनुं रस्वस्तवीयस्तरग्रीवं पीवरदोषतोद्गतनक घ्रूरांसु दूरोल्बणं। व्योमोल्लङ्घिघनागणोपमघन प्रध्वाननिर्धावितस्पर्धालुप्रकरं नमामि भवतः तन्नारसिंहं वपुः। नूनं विष्णुरयन्निहम्यमुमिति ब्राह्म्यद्गदा भीषणं दैत्येन्द्रं समुभाद्रवन्दमधृताः तोर्भ्यां पृथुभ्याममुं। वीरो निर्गलितोत खड्गपलके गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासोद्यतं त्वामहो। भ्राम्यन्तं दितिजादमं पुनरपि प्रोद्गृह्य दोर्भ्यां जवात् द्वारे तोरुयुगे निपात्य नखरान् व्युत्थाय वक्षो भुवि। निर्बिन्दन् अधिगर्भनिर्भरगलत् रक्ताम्बुबद्धोत्सवं पायं पायमुदैरयो बहुजगत् संहारि सिंहारवान्। त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तोन्नमद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीं चाकाद्यमाने त्वयि। भ्राम्यद्भूमिविकम्बिताम्बुदिकुलं व्यालोलशैलोत्करं प्रोसत्पत्कचरं चराचरमहो दुस्ताम् अवस्थां दधौ। तावन्मांसवपाकराळवपुषं घोरान्ध्रमालाधरं त्वामध्ये सबमिद्धरोषमुषितं दुर्वारगुर्वारवम्। अभ्येतुं न शशाक कोऽपि भुवने दूरस्थिता भीरवः सर्वे सर्वविरिञ्च वासवमुखाः प्रत्येकमस्तोषत। भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्य भभये कारुण्यभाराकुलः। शान्तस्त्वं करमस्य मूर्ध्नि समधाः स्तोत्रैरदोद्गायतः तस्याकामधियोऽपि ते नितवरं लोकाय चानुग्रहम्। एवं नाटितरौद्रचेष्टितविभो श्रीतापनीयाभितः श्रुत्यन्त स्फुटगीत सर्वमहिमन् अद्यन्तशुद्धाकृते। तद्दादृङ्निखिलोत्तरं पुनरहो कस्त्वां परो लङ्घयेत् प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि मां। प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि मां। प्रह्लादप्रिय हे मरुत्पुरपते। सर्वामयात् पाहि मां। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।